अतः तद्भुत क्रीडितक्रमेण शुत् हरेर प्रतिमा नहाबला कंस बदादिजन्म मनु प्रभे मगधेन्ध्रमुख्या तदद्भुत क्रीडितक्रमेण शुत् हरेर महाबलान् कंसवदादिजन्मा मन्युप्रभेदे मगधेन्द्रमुख्यान् गोपालडिम्बो नरपालहन्ता कुले यदोरञ्चितमातपत्रम् अन्यच्च भूं यामधरोत्तरत्वं हन्तेदिवादान् प्रभुरभ्यदन्तः प्रभुरभ्यदन्तत् अलादिभिर् ह्येति वरैर्यथार्हं रताङ्गमुख्यैरपि रामकृष्णो स्ववृत्तियोग्यावसरोपयातैः प्राचीं श्रियं प्रादुर्भावयेतां स्वधैत्यजिद्वद्यवरुतिनानीनां सम्प्रापकं सारथिमात्रशेषं पुनः प्रवृत्तानुशयपुरीं स्वां निन्येजरासन्दमहार्घ्यसन्दहासमाहृतैः सैन्यमहासमृत्समुद्रैः आयातमस्टादशा फरायन देहावशेषं देवशेषं प्रजिगाधीन देहेन भीमेन विभेत्म्छन स्वदत्तिया मुचुकुंददृष्ट्या भस्वशेषो भविता धुत यहात्मातोषं यलपूर्व यवन प्रच्यु बल से चाहूम भूम यदाग्रतं म्लेच्च मृगाधिपानां सकष्टकोटिगुणितं सकष्टं पञ्चद्वमायास्यति पञ्चसख्यं तदा गमेयादव पुङ्गवानां विप्रावमानोपनतं विषादं निवारयामासनवासुदेवः प्रज्ञापयन् ब्राह्ममृषे प्रभावम् यपरावरसः समन्त्र्यसार्ध्यं यदुवंशवृद्धैः विघातुमिच्छन्मधुरां शुभं युः सङ्कल्पयामास पुरीं तदन्यां स्वयं प्रवृत्तैरपि विष्णवीरैः त्रातुं क्षमां त्रासिदैत्यलोकः अनन्यसाधारणशक्तिरन्यां सङ्कल्पयामास पुरीमपूर्वां जघोदरित्रीमिव जामदग्र्यः दज्ञः कौलीमयोध्यामिव कौसलेन्द्र अचिन्त्यवृत्तिर्मधुराम निन्द्या तज्जन्म जातो महिमा तु नैना परित्यजन्नस्य भिमत्य प्रतिष्ठन् व्याप्त शुभं व्यक्तिपदं तदग्र्यम् अनन्यभाजाम भजत्स देवः तस्मिन् सतां प्रागिव सन्निधानम् अकंस पद्मामिव वाहिनीं सामतकार्याम सत्रशाला शून्यां पुरी प्रेक्ष जगाम शौरी चिरावशेषद्विदाश्वो वयोदा शुकादिभाजन शेषूक्ता मणिप्रभाशेषित दीका सा नाधुर्यपदी तदासी प्राचीन आदृत्य निवास भूमि प्रत्यंगुखी पद्धति मधदान चिं पदम उत्सारयन्दूलिमिवाग्रयै विनिरदिशन वासमिवादि दूरात् प्रत्युग्घमा प्रत्युग्घमाय त्वरयन्निवाब्दिम मरुद्भव मरुद्भवो मंदविदूदकेतुः प्रबूतबीमोन्नदनागनकरा पारिप्लवै वैरूर मिमति तुरंगैः अपूर्ववारान् निधिमा व्रजन्ति स्वयं तथा शौरि च मूरभूत्सा समेतिमांसात्पदवाहिनीयं शिष्णासया हन्तजिगीषया वा इति प्रभूताद्भुतवैव वां ताम् उपेन्द्रनाथाशङ्के गतागतैर्यादद्दुमिव प्रवृत्तैः आसीत् तामद्भुतभीमवेगौ मितप्रतिच्छन्द छन्दतया प्रतीक्ष्यो वेलावने मघिय असा सैन्यर वेण सद्यः पयोdirन्त इदती वृषमा बबासे भयेन तुष्नीमिव बाव्यमानः प्रदीक्षसेनानुपदाम वदावमानं पत्यां पत्यान दीनाम प्रनिधीयमानः प्रकाशयं सर्वजनानुकूल्यं समीरणो मन्दतरं चचार वदान्निव स्वागतमागतेभ्यः प्रभूतसन्तोषभवैप्रणादैः तरङ्गहस्तप्रहितैः सरस्वान् अभ्यर्चयामास यदून् पयोभिः चिरप्रयातं परिहृत्तशय्याम् अभ्यागतं वारिधिराधरेण मिथः प्रार्थायत अप्रसादम् निवेशय निवेश्य सेना मुद्दे समीपे तालांक संभावितराज ताले दयार धर्मे घोपा मदेखबुमा विश्वम्बरो विश्वमय विश्वमयान चकारे कदाचिदात्मानं मवाप तरत्नम् कपालि नमचंद्रकलावतम्सम श्रमम् शमम् सुबिक्षाम् अनारतप्राप्तजयोध्यमानां धर्मं निजं धारयतां यदूनाम् अपत्यरक्षोचितमन्तरीपं दिव्योपमं देयमिहत्वयेति सदस्य दिक्पालनिवासकल्पां विदित्सतो वृष्णिपुरीं विशालाम् अगाधपातपरिखां बिबुगुप्तं दीप्तं ददो दुर्गविधानयोग्यं बलोत्तराणामपि भग, भग्वमित्रं स्वीतं यदूनां कुलमीक्षमानः अवध्ययन् विश्वविधर्थशास्त्रं दु दुराक्रमं दुर्गमियेष कर्तुं सशासिता शास्त्रमनुप्रतस्थे कर्मा तदे कर्मफलप्रदाता प्रभुस्वबुद्ध्यैव जगन्ति गोप्तुं कुर्वीतभाग्यैरपि किं न गुप्तिं प्रभूतरत्नद्युदिकेसरं तत्प्रभालपत्रोगपरीतपाश्पार्श्वम् स्थानम् अरेरिष्टतमं तदासीत् सम्भूतिराजीवमिवेन्धिराया प्रचोदितस्तत्र च विश्वकर्मा नाथप्रसद्यै नलिनासनाद्यैः रत्यादिवै चित्र चित्र्यवतीं वितेनें राशिं गुणानामिव राजधानीं सशिल्पविद्यां विधिनोपदिष्टां अशेषतो नूनमधीत्यताक्ष्यात् शुभानि तस्यां भवनानि कर्तुं सौधेषु दिव्येषु चकारयोग्यां गतागतार्थं मरिवाहिनीनां सेतुं च योगेन भवन्तसिन्धौ चकारदिग्भागविमूढतां यः प्रत्यर्तीनां चक्रधरप्रभावात् नलेन पूर्वं स्वसुतेन सृष्टाद् नवीनमन्यूनतरं स्वक्लुप्तं समीक्ष तुष्यन्नपि विश्वकर्मा नाथाय रोचेत न वेत्यतां यत् ससेतुरास्कन्दितकुलयुग्मः सङ्कल्पितो वासवलोकतक्ष्णा महापुरीं तां च महीं च मातुं मध्ये मध्येतुलादण्डैवार्पितोऽभूत् निवेदितां निर्जलशिल्पिनैव स्वयं चमत्कारवताः सुलृप्ताम् अदृष्टपूर्वामिव विश्वदर्शी दृष्टिः द्रष्टुमियेष नाथः निजप्रतिच्छन्दनिदर्शनीयो मृग्योपमानान्तरमुष्टकान्तिम् उदन्वता दत्तकरेण देवः प्रदर्शितां पूर्वमवैक्षतैनाम् अनन्यदृष्टिं नगरी नवीना विस्मेरतां विष्पतिं निनाय स्वयंप्रभैः सौधभरैरुदारैः तुङ्गैः सुमेरोरिव रत्नसिङ्गैः तामद्भुतां तारकिताग्रसौदां धर्मस्य पूर्णामिवयोगसिद्धिं सपौरभृत्यस्समयान्ववेक्षि विवेश्यन् ब्रिश्यन, वृष्ण्यन्दकयूतनाथः परेण नाकं प्रलयानभिज्ञां दीयते यस्य पुरीमचिन्त्यां सलोकनाथो विददेशनाथां दूरादिकां द्वारवतीं दिवोऽपि विधाय यस्यां विदितै स्वचिन्हाइ ही यदौन यदात्तान निवेश दुष्टान धामेव नादत्रितशाबिनंदिया हम तेक्त्यामयोद्यामदुराम चमे ने उदन्बदी विहोमतले चलगना हम दृष्टो बयादर्पन्न दर्शनीय यामहत बुतामात मपुरीम छदेवाह चायामुमंजन तमितक प्राकार जक्रम प्रतिबिंत रंगई नम बुदी बुझ्त अमर्थ्य मुख्य जातकोपै अक्षोव्यता व्याकुते यहाँ योदपर्यंकुषा वधूना संग्रघ निश्वासगुण समीर पद्मशु नून प्रतिशन प्रभाते गतागत व्यातिगवाक्षवर्त्मा जाला गुरुधूमजा सन्दिधपावत सन्नी अवासय नूनमहार्यगंधा आसेदुशाम नागसदाम विमानान परार्त्यरत्न प्रचितात्मभिर्याप्राजाद मालाभिरलंक्रति त्रांक्रतांगी नातोप ना तो पयोधो ननंद दृष्टवेवनिजाम विज्ञान मनिप्रदीप प्रशमप प्रयुक्ते विहार विफले अपत्रपाया समयेऽपि यस्याम् अभूतनास्ता परमार्थदीपे प्रायेण यत्र प्रमथा जनानां नित्यं गुणैरप्रतिमैर्निरुद्धाः संस्कारयोगादपि लब्धसत्त्वाः चित्रार्पिता नाकसदो विचेरुहो यदन्तरेयामिकवारणानाम् आसेदुषां मम भुनिधेरम्भिख्यां कराभिमर्शेषु पुनश्चकासुः कल्लोललग्नाः युवकर्णशङ्कः सोदेशु यस्यां युवसेऽपि तेषु त्रिविट्टपादब्जदिकोन्नतेषु व्रीलातिभारान्नमिता इवासन् वैमानिकैरद्युषिताभिमानाः नषद्भिरासन् व्यसनानि पुंसां यद्वासिन्नामीति भिरूर्मिभिर्वां योगयत्ने नविनयी बचान्ते जगन्य जगद्धातरि बुद्धिरेकाम अधेशकालप्रविभाग बाजा भूमना जगद्धात तुरचिंत्य भूम भूमना यस्यां विघारो पवनान जबूवन समादी योग ज्ञानित बोवनानि अनंहसाम अद्वर्धीक्षितानाम आग्वान तप प्रागभि अबुंगत्रस्नानी अभीम शनित्यम् यत्रस्वयम् यज्ञातनुस्सदेवाहां नदीप्रसुदा यवराज कन्या रसोदेरुर् मिपदम् भजन्त्याहां विरक्तबाप्यम् तमबाप्ययस्यां रागोपपन्ना रमयां बभुवः प्रवालचित्री कृतजालकस्त्री ही साला प्रदासंप्रदा पत्रजाला परिष्किताभद्रमुर्गा धीबिर्या बभो स्मरस्येव विकारवन्य अनुक्षरन्त्या दुहिनां शुबिम्भाद् अनुक्षरन्त्याश्रुतयानुलुप्तैः चित्रप्रक्लृप्तैरभियत्रसौदैः नित्यं नवीनैरिव निर्भवासे स्वभैभवैर स्ववैभवैरप्रतिरूपशोभैः व्यक्तश्रियो वाङ्मनसानुवृत्यैः तिरोद तिरोदधुर्यत्र नरेन्द्रवासाः स्वयंप्रभां देवसभां सुधर्मां विभूतिभेदैरनुपप्लवैर्या भोगार्तिनां भूमिगताप्यभौमे भौमैः निवारयामास तपोदनानां वासादरं वासवराजधान्यां यत्सौदरत्नप्रकरेषु विष्पग् प्रसारितैरन्वहमैकमुख्यात् करैसगस्त्रे करैसहस्ररेण गृहीतदीप्तिः प्रद्योतते नूनमतीव बाष्मान्यच्चन्द्रशालासु निषेदुषीनां गृहीदृशाम् आरमनिप्रकाशैः तिरस्क्रियां प्राप्य निलज्जमानाः तारागना नूनमदश्चरन्ति गृहेषु यस्यां मणिभित्तिभागे प्रतिक्षणं दृष्टमुखेन्दुबिम्बः वधूजनकेवलमग्रहस्तैः आदत्तमङ्गल्यतया मङ्गल्यतया आत्मदर्शम् अनञ्चदिप्रतिमाभिरामैः अचस् अजस्रमाक्रान्तदिशावकाशैः अभावयद्गोपुरवैभवैर्याः विश्वप्रसूतेरिव वैश्वरूप्यम् सरोभिरुल्लासितपुष्कर श्रीः सङ्गोञ्छितैः सङ्गमितप्रता प्रयागा प्रभासिता रत्नगनांशुभिर्या धर्माश्रयानामिव संसदासीत् असद्भिरुच्चैः श्रवसं हय ह्यहा हयाग्रैः हैरावतं दन्तिवरैश्च तृप्तैः है नरोत्तमैर्नाकनरोत्तमैर्नाकशतश्च या याभूत शुभ्रूभिरब् यप्सरस स्वयं द्यौः वप्रेषु यस्या स्फटिकप्रदेशान्द्वाराभिमात्मानात् द्रुतमापतन्तः अवापुराघन्तुजनासलीलैः अन्तस्मिते नागरकैर्निरोधनिरोधं पयोभिरच्य स्फटिकद्रपा स्फटिकद्रवाभावैः तवीयसां दश्चनमाददानैः सुधाधिकस्वाधुरसैरविन्दन् स्वन्तोपमां यत्र सतां सरस्यः यामेकचित्प्रसमीक्षतुष्यन् याधोनिदाराहि तद्दिष्टिवृद्धिं लज्जामयासीदिव विश्वकर्मा लङ्कादिनिर्माणकथाप्रसङ्गे समग्ररत्नोगशुभि समग्ररत्नोगशुभाकृतिं यां सनायकां मध्यजुषा त्रिधाम नारम्याम ही हृद्याम युदयेन नूनम रत्नाकरो रत्नमदत मदत्त भूषाम अभिन्न सत्वान नभसप परस्मात क्षीरोध देरम शुमतस्च बिंबात रमासकस्य प्रणिधान बाजाम बाजाम याभूत प्रियम व्यक्ति पदम प्रतिव्याम यत्सोध बाजाम निशिशुंदरीना मुकेंद विश्चूषितकांति मिंदुम सद्यस्वनिष्यन्द सुधाप्रवाहिः आप्याय यामासुरिवेन्दुकान्ताः उद्वेलचञ्चत्तुरघोर्मिमालाम् चन, उद्दोषितामुत्सवतूर्यघोषैः प्रभूतरत्नोगनिधिं पयोदिः यामद्भुतां याच तमन्वकि कार्षीद् यद् यद्वप्रशैलेषु दिवापि सिन्धोः आस्पालनादुत्पतितैः प्रसद्भी हे मुक्ता भला दर्शनीये हे आलक्षेतारो घमसु घमभूत विहा यहाँ कल्लत्र पुत्रा दिशाम जस्त्रम दीर्घायुशां मित्रसताम जनानाम धर्मे कबाजा मितरे कुमारता हा प्रायश्वयम सन्निदस्पदु सभूत्ये राजसा रामजनार प्राप्तप्रकाशापि यदुप्रवीरये हे सत्यवरा नि त्रिलोकी चक्षुस्मती चंद्र दिवाक्या प्रभुनाशकदन न वर्ण्यता दिगुनैरमुश्च नहीनैरवेक्षता श्रुति तस् बहुता निशमता ततश्रियम ववापसापुरी स्वयंजनी कि श्वेत में श्वेतमे वरीफम परणतमुत किंचिभागेय वरुण

अनितुरतुलारोहणीयामभिज्ञां तन्मध्ये विरचितशिल्पमेरुकल्पं वैचित्यादप्रभृतवैजयन्त गर्वं प्रस्पष्टं निजमिव पारमेट्टमुख्या मुव्र्याम। मुव्र्यां प्रासादं प्रभुरदि वासयाञ्चकार रामः पुनर् व्रजमुपेत्यभिघारभेदैः आश्वासयञ्जकचरैः सकृतश्च सर्वान् विश्रानितां दुहितरं वरुणेन विन्दन् सीरावकृष्टयमुना स्नपितो विजग् विजग्रे प्रत्यञ्चमब्धिमवधूतवतोदूरं दग्धुश्च कूलमिव दक्षिणमस्त्रभूम्ना आकर्षतश्च सरितं सवृतं सव, सवित्रीप्रसूताम् रामस्य तस्य शशुभे रसिकस्य लीला पद्मयोनिवचनादुपनीतां प्राक्तनीं प्रियतमामिव कान्तिं रेवतस्य तनयामनुरूपां रेवतीं च परिणीयसरे मे प्राक्तने प्रियतमामि वकान्तिम रेवदस्य दन्यामनरूपाम रेवदीम च चा परिनियसरे मे इदिक कविदार किकसिमहस्य सर्वदंद्रस्पदंद्रस्य शिमत्वेन कटनादस्य वेदान्ताचार्यस्य कृतिशो यादवाप्यदये महाकाव्ये एकादशसर्गाम